ओम श्री गणेश मार्तंड स्तोत्रम। ओम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुर्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणं हरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत। इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनिमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचिद्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः। ऋण रोगतिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा। इति श्री रणमोचक मंगलस्तोत्रं सम्पूर्णम्। ओम श्री गणेश मार्तंड स्तोत्रम्। ओम सिंदूरवर्णं द्विभुजं गणेशं
लम्बोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम् सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुर्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं तृणं हरस्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामन्यमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रम् अङ्गारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचिद् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः ऋण रोगतिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा इति श्रीरणमोचक मंगलस्तोत्रं सम्पूर्णम्। ओम श्री गणेश मार्तंड स्तोत्रम्। ओम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्
सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुर्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणं हरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत। इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामन्यमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः। ऋण रोगतिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा। इति श्री ऋणमोचक मंगल स्तोत्रम् संपूर्णम्। ओम श्री गणेश मार्तंड स्तोत्रम्। ओम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे।
त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुर्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणं हरस्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत। इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामन्यमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः। ऋण रोगतिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रम् सम्पूर्णम्। ओम श्री गणेश मार्तंड स्तोत्रम्। ओम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। हिरण्यकश्यपादीनां
वधार्थे विष्णुर्चितः सदैव पार्वती पुत्रः ऋणं नाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणं नाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणं नाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणं हरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः। दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत। इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनिमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचिद्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः। ऋण रोगतिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रं सम्पूर्णम्। ओम श्री गणेश मार्तंड स्तोत्रम्। ओम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणं नाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वती पुत्रः ऋणं नाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुर्चितः सदैव पार्वती पुत्रः ऋणं नाशं करोतु मे। महिषस्य वधे देव्या
गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणं हरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत। इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामन्यमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रं मङ्गारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः। ऋण रोगतिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा। इति श्री रणमोचक मंगल स्तोत्रम संपूर्णम्। ओम श्री गणेश मार्तंड स्तोत्रम्। ओम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुर्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः
सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणं हरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत। इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामन्यमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहं। स्तोत्रं मङ्गारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः। ऋण रोगतिदारिद्र्यं ये चान्येऽपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा। इति श्री ऋणमोचक मंगल स्तोत्रम संपूर्णम्। ओम श्री गणेश मार्तंड स्तोत्रम। ओम सिंदूरवर्णं द्विभुजं गणेशं लंबोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगार्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुर्चितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणं नाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणं हरस्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यदारुणं त्यक्ता कुबेरसमतां व्रजेत। इति श्री मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामनिमानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिनमप्रभं कुमारशक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रम् अङ्गारकस्य पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमासु विनाशयः। ऋण रोगतिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्तृदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरषे तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशाभिः श्लोकैर्य स्तौति च धरासुतं महतिं श्रियमुवाप्नोति यः परो धनुदो युवा। इति श्री ऋणमोचक मंगल स्तोत्रम् संपूर्णम्।